कमलकनकवर्णं प्रज्वलत्पावकाक्षम् सरसिजनिभवक्त्रं सर्वदा सुप्रसन्नम्। पटुतरघनगात्रं कुण्डलालङ्कृताङ्गम् रणजयकरवालं रामदूतं नमामि। अञ्जनासुप्रजावीरपूर्वा सन्ध्या प्रवर्तते। उत्तिष्ठ हरिशार्दूलकर्तव्यं दैवमाह्निकम्। उत्तिष्ठोत्तिष्ठ हनुमान् उत्तिष्ठ विजयध्वज। उत्तिष्ठ विरजाकान्त त्रैलोक्यं मङ्गलं कुरु। श्रीरामचन्द्र चरणाम्बुजमत्तभृङ्ग श्रीरामचन्द्र जपशील भवाब्धिपोत। श्रीजानकी हृदयतापनिवारमूर्ते। श्रीवीरधीर हनुमन्तव सुप्रभातम्। श्रीरामदिव्यचरितामृतस्वादलोला श्रीरामकिङ्करगुणाकर दीनबन्धो। श्रीरामभक्तजगदेकमहोग्रशौर्य। श्रीवीरधीर हनुमन्तव सुप्रभातम्। सुग्रीवमित्रकविशेखरपुण्यमूर्ते। सुग्रीव राघव समागम दिव्यकीर्ते। सुग्रीवमन्त्रिवरशूलकुलाग्रगण्या। श्रीवीरधीर हनुमन्तव सुप्रभातम्। भक्तार्तिभञ्जन दयाकर योगि वन्द्य। श्रीकेसरी प्रियतनूज सुवर्णदेह। श्रीभास्करात्मजमवोऽम्बुज चञ्चरीका। श्रीवीरधीर हनुमन्तव सुप्रभातम्। श्रीमारुतप्रियतनूज महाबलाढ्या। मैनाकवन्दितपदाम्बुजदण्डितारिन्। श्रीउष्ट्रवाहनसुलक्षणलक्षिताङ्गा। श्रीवीरधीर हनुमन्तव सुप्रभातम्। पञ्चाननस्य भवभीतिहरस्य रामा। पादाब्जसेवनपरस्य परात्परस्य। श्रीयाञ्जनाप्रियसुतस्य सुविग्रहस्य। श्रीवीरधीर हनुमन्तव सुप्रभातम्। गन्धर्वयक्षभुजगाधिपकिन्नराश्च। आदित्य विश्ववसुरुद्रसुरर्षिसङ्घाः। सङ्कीर्तयन्ति तव दिव्यसुनामपङ्क्तिम्। श्रीवीरधीर हनुमन्तव सुप्रभातम्। श्रीगौतमी च्यवनतुम्बुरनारदात्री। मैत्रेय व्याजजनकादिमहर्षिसङ्घाः। गायन्ति हर्षिभरितास्तव दिव्यकीर्तिम्। श्रीवीरधीर हनुमन्तव सुप्रभातम्। भृङ्गावली च मकरन्दरसं पिबेद्वै। कूजन्त्युतार्धमधुरं चरणायुधाच्च। देवालये गणगभीरसुशङ्खघोषाः। श्रीवीरधीर हनुमन्तव सुप्रभातम्। सरोवरसुपुण्यपवित्रतीर्थ मादाय हेमललशैश्च महर्षिसङ्घा तिष्ठन्ति त्वच्चरणपङ्कजसेवनार्थम्। श्रीवीरधीर हनुमन्तव सुप्रभातम्। श्रीसूर्यपुत्रप्रियनाथ मनोज्ञमूर्ते वातात्मजातकपिवीरसुपिङ्गलाक्ष सञ्जीवराय रघुवीरसुभक्तवर्य। श्रीवीरधीर हनुमन्तव सुप्रभातम्। कनकवर्णं प्रज्वलत्पावकाक्षं सरसिजनिभवक्त्रं सर्वदा सुप्रसन्नम्। पटुतरघनगात्रं कुण्डलालङ्कृताङ्गं रणजयकरवालं रामदूतं नमामि। अञ्जनासुप्रजावीरपूर्वा सन्ध्या प्रवर्तते। उत्तिष्ठ हरिशार्दूलकर्तव्यं दैवमाह्निकम्। उत्तिष्ठोत्तिष्ठ हनुमान् उत्तिष्ठ विजयध्वज। उत्तिष्ठ विरजाकान्त त्रैलोक्यं मङ्गलं कुरु। श्रीरामचन्द्र चरणाम्बुजमत्तभृङ्ग श्रीरामचन्द्र जपशील भवाब्धिपोत श्रीजानकी हृदयतापनिवारमूर्ते। श्रीवीरधीर हनुमन्तव सुप्रभातम्। श्रीरामदिव्यचरितामृतस्वादलोला श्रीरामकिङ्करगुणाकरदीनबन्धो श्रीरामभक्तजगदेकमहोग्रशौर्य। श्रीवीरधीर हनुमन्तव सुप्रभातम्। सुग्रीवमित्रकविशेखरपुण्यमूर्ते सुग्रीवराघवसमागमदिव्यकीर्ते सुग्रीवमन्त्रिवरशूलकुलाग्रगण्य। श्रीवीरधीर हनुमन्तव सुप्रभातम्। भक्तार्तिभञ्जनदयाकरयोगिवन्द्य श्रीकेसरी प्रियतनूज सुवर्णदेह श्रीभास्करात्मजमवोऽम्बुजचञ्चरीक। श्रीवीरधीर हनुमन्तव सुप्रभातम्। श्रीमारुतप्रियतनूज महाबलाढ्या मैनाकवन्दितपदाम्बुजदण्डितारिन् श्रीउष्ट्रवाहनसुलक्षणलक्षिताङ्गा। श्रीवीरधीर हनुमन्तव सुप्रभातम्। पञ्चाननस्य भवभीतिहरस्य रामा पादाब्जसेवनपरस्य परात्परस्य श्रीयाञ्जनाप्रियसुतस्य सुविग्रहस्य। श्रीवीरधीर हनुमन्तव सुप्रभातम्। गन्धर्वयक्षभुजगाधिपकिन्नराश्च आदित्यविश्ववसु। रुद्रसुरर्षिसङ्घाः सङ्कीर्तयन्ति तव दिव्यसुनामपङ्क्तिम्। श्रीवीरधीर हनुमन्तव सुप्रभातम्। श्रीगौतमी च्यवनतुम्बुरनारदात्री मैत्रेय व्याजजनकादिमहर्षिसङ्घाः गायन्ति हर्षिभरितास्तव दिव्यकीर्तिम्। श्रीवीरधीर हनुमन्तव सुप्रभातम्। भृङ्गावणी च मकरन्दरसं पिबेद्वै कूजन्त्युतार्धमधुरं चरणायुधाच्च देवालये गणगभीरसुशङ्खघोषाः। श्रीवीरधीर हनुमन्तव सुप्रभातम्। पम्पा सरोवरसुपुण्यपवित्रतीर्थ मादाय हेमनलशैश्च महर्षिसङ्घा तिष्ठन्ति त्वच्चरणपङ्कजसेवनार्थम्। श्रीवीरधीर हनुमन्तव सुप्रभातम्। श्रीसूर्यपुत्रप्रियनाथ मनोज्ञमूर्ते वातात्मजातकपिवीरसुपिङ्गलाक्ष सञ्जीवराय रघुवीरसुभक्तवर्य। श्रीवीरधीर हनुमन्तव सुप्रभातम्। कनकवर्णं प्रज्वलत्पावकाक्षं सरसिजनिभवक्त्रं सर्वदा सुप्रसन्नम्। पटुतरघनगात्रं कुण्डलालङ्कृताङ्गं रणजयकरवालं रामदूतं नमामि। अञ्जनासुप्रजावीरपूर्वा सन्ध्या प्रवर्तते। उत्तिष्ठ हरिशार्दूलकर्तव्यं दैवमाह्निकम्। उत्तिष्ठोत्तिष्ठ हनुमान् उत्तिष्ठ विजयध्वज। उत्तिष्ठ विरजाकान्तत्रैलोक्यं मङ्गलं कुरु। श्रीरामचन्द्रचरणाम्बुजमत्तभृङ्ग श्रीरामचन्द्र जपशील भवाब्धिपोत श्रीजानकी हृदयतापनिवारमूर्ते। श्रीवीरधीर हनुमन्तव सुप्रभातम्। श्रीरामदिव्यचरितामृतस्वादलोला श्रीरामकिङ्करगुणाकरदीनबन्धो श्रीरामभक्तजगदेकमहोग्रशौर्य। श्रीवीरधीर हनुमन्तव सुप्रभातम्। सुग्रीवमित्रकविशेखरपुण्यमूर्ते सुग्रीवराघवसमागमदिव्यकीर्ते सुग्रीवमन्त्रिवरशूलकुलाग्रगण्या। श्रीवीरधीर हनुमन्तव सुप्रभातम्। भक्तार्तिभञ्जनदयाकरयोगिवन्द्य श्रीकेसरी प्रियतनूज सुवर्णदेह श्रीभास्कर। अमरात्मजमवोऽम्बुजचञ्चरीका। श्रीवीरधीर हनुमन्तव सुप्रभातम्। श्रीमारुतप्रियतनूज महाबलाढ्या मैनाकवन्दितपदाम्बुजदण्डितारिन्। श्रीउष्ट्रवाहनसुलक्षणलक्षिताङ्गा श्रीवीरधीर हनुमन्तव सुप्रभातम्। पञ्चाननस्य भवभीतिहरस्य रामा पादाब्जसेवनपरस्य परात्परस्य श्रीयाञ्जनाप्रियसुतस्य सुविग्रहस्य श्रीवीरधीर हनुमन्तव सुप्रभातम्। गन्धर्वयक्षभुजगाधिपकिन्नराश्च आदित्यविश्ववसुरुद्रसुरर्षिसङ्घाः सङ्कीर्तयन्ति तव दिव्यसुनामपङ्क्तिम्। श्रीवीरधीर हनुमन्तव सुप्रभातम्। श्रीगौतमीच्यवनतुम्बुरनारदात्री मैत्रेय व्याजजनकादिमहर्षिसङ्घाः गायन्ति हर्षिभरितास्तव दिव्यकीर्तिम्। श्रीवीरधीर हनुमन्तव सुप्रभातम्। भृङ्गावणी च मकरन्दरसं पिबेद्वै कूजं त्युतार्धमधुरं चरणायुधाच्च देवालये गणगभीरसुशङ्खघोषाः श्रीवीरधीर हनुमन्तव सुप्रभातम्। पम्पा सरोवरसुपुण्यपवित्रतीर्थ मादाय हेमललशैश्च महर्षिसङ्घा तिष्ठन्ति त्वच्चरणपङ्कजसेवनार्थम्। श्रीवीरधीर हनुमन्तव सुप्रभातम्। श्रीसूर्यपुत्रप्रियनाथ मनोज्ञमूर्ते वातात्मजातकपिवीरसुपिङ्गलाक्ष सञ्जीवराय रघुवीरसुभक्तवर्य श्रीवीरधीर हनुमन्तव सुप्रभातम्। कनकवर्णं प्रज्वलत्पावकाक्षं सरसिजनिभवक्त्रं सर्वदा सुप्रसन्नम्। पटुतरघनगात्रं कुण्डलालङ्कृताङ्गम् रणजयकरवालं रामदूतं नमामि। अञ्जनासुप्रजावीरपूर्वा सन्ध्या प्रवर्तते। उत्तिष्ठ हरिशार्दूलकर्तव्यं दैवमाह्निकम्। उत्तिष्ठोत्तिष्ठ हनुमान् उत्तिष्ठ विजयध्वज। उत्तिष्ठ विरजाकान्त त्रैलोक्यं मङ्गलं कुरु। श्रीरामचन्द्र चरणाम्बुजमत्तभृङ्ग श्रीरामचन्द्र जपशील भवाब्धिपोत श्रीजानकी हृदयतापनिवारमूर्ते। श्रीवीरधीर हनुमन् तव सुप्रभातम्। श्रीराम दिव्यचरितामृतस्वादलोल श्रीराम किङ्कर गुणाकर दीनबन्धो श्रीराम भक्त जगदेक महोग्रशौर्य श्रीवीरधीर हनुमन् तव सुप्रभातम्। सुग्रीवमित्र कविशेखर पुण्यमूर्ते सुग्रीव राघव समागम दिव्यकीर्ते सुग्रीव मन्त्रिवर शूलकुलाग्रगण्य श्रीवीरधीर हनुमन् तव सुप्रभातम्। भक्तार्तिभञ्जन दयाकर योगि वन्द्य श्रीकेसरी प्रियतनूज सुवर्णदेह श्रीभास्करात्मजमवोऽम्बुज चञ्चरीक श्रीवीरधीर हनुमन् तव सुप्रभातम्। श्रीमारुतप्रियतनूज महाबलाढ्या मैनाकवन्दितपदाम्बुजदण्डितारिन् श्रीउष्ट्रवाहन सुलक्षणलक्षिताङ्ग श्रीवीरधीर हनुमन् तव सुप्रभातम्। पञ्चाननस्य भवभीतिहरस्य रामा पादाब्जसेवनपरस्य परात्परस्य श्रीयाञ्जनाप्रियसुतस्य सुविग्रहस्य श्रीवीरधीर हनुमन् तव सुप्रभातम्। गन्धर्वयक्षभुजगाधिपकिन्नराश्च आदित्यविश्ववसुरुद्रसुरर्षिसङ्घाः सङ्कीर्तयन्ति तव दिव्यसुनामपङ्क्तिम् श्रीवीरधीर हनुमन् तव सुप्रभातम्। श्रीगौतमीच्यवनतुम्बुरनारदात्री मैत्रेय व्याज जनकादिमहर्षिसङ्घाः गायन्ति हर्षिभरितास्तव दिव्यकीर्तिम् श्रीवीरधीर हनुमन् तव सुप्रभातम्। भृङ्गावणी च मकरन्दरसं पिबेद्वै कूजं त्युतार्धमधुरं चरणायुधाच्च देवालये गणगभीरसुशङ्खघोषाः श्रीवीरधीर हनुमन् तव सुप्रभातम्। पम्पा सरोवर सुपुण्यपवित्रतीर्थ मादाय हेमललशैश्च महर्षिसङ्घा तिष्ठन्ति त्वच्चरणपङ्कजसेवनार्थम् श्रीवीरधीर हनुमन् तव सुप्रभातम्। श्रीसूर्यपुत्र प्रियनाथ मनोज्ञमूर्ते वातात्मजातकपिवीरसुपिङ्गलाक्ष सञ्जीवराय रघुवीरसुभक्तवर्य श्रीवीरधीर हनुमन् तव सुप्रभातम्। कनकवर्णं प्रज्वलत्पावकाक्षं सरसिजनिभवक्त्रं सर्वदा सुप्रसन्नम्। पटुतरघनगात्रं कुण्डलालङ्कृताङ्गम् रणजयकरवालं रामदूतं नमामि। अञ्जनासुप्रजावीरपूर्वा सन्ध्या प्रवर्तते। उत्तिष्ठ हरिशार्दूलकर्तव्यं दैवमाह्निकम्। उत्तिष्ठोत्तिष्ठ हनुमान् उत्तिष्ठ विजयध्वज। उत्तिष्ठ विरजाकान्त त्रैलोक्यं मङ्गलं कुरु। श्रीरामचन्द्र चरणाम्बुजमत्तभृङ्ग श्रीरामचन्द्र जपशील भवाब्धिपोत। श्रीजानकी हृदयतापनिवारमूर्ते। श्रीवीरधीर हनुमन्तव सुप्रभातम्। श्रीरामदिव्यचरितामृतस्वादलोल श्रीरामकिङ्करगुणाकर दीनबन्धो। श्रीरामभक्तजगदेकमहोग्रशौर्य। श्रीवीरधीर हनुमन्तव सुप्रभातम्। सुग्रीवमित्रकविशेखर पुण्यमूर्ते। सुग्रीव राघव समागम दिव्यकीर्ते। सुग्रीवमन्त्रिवरशूलकुलाग्रगण्य। श्रीवीरधीर हनुमन्तव सुप्रभातम्। भक्तार्तिभञ्जन दयाकर योगि वन्द्य। श्रीकेसरी प्रियतनूज सुवर्णदेह। श्रीभास्करात्मजमवोऽम्बुज चञ्चरीक। श्रीवीरधीर हनुमन्तव सुप्रभातम्। श्रीमारुतप्रियतनूज महाबलाढ्या। मैनाकवन्दितपदाम्बुजदण्डितारिन्। श्रीउष्ट्रवाहनसुलक्षणलक्षिताङ्ग। श्रीवीरधीर हनुमन्तव सुप्रभातम्। पञ्चाननस्य भवभीतिहरस्य रामा। पादाब्जसेवनपरस्य परात्परस्य। श्रीयाञ्जनाप्रियसुतस्य सुविग्रहस्य। श्रीवीरधीर हनुमन्तव सुप्रभातम्। गन्धर्वयक्षभुजगाधिपकिन्नराश्च। आदित्यविश्ववसुरुद्रसुरर्षिसङ्घाः। सङ्कीर्तयन्ति तव दिव्यसुनामपङ्क्तिम्। श्रीवीरधीर हनुमन्तव सुप्रभातम्। श्रीगौतमी च्यवनतुम्बुरनारदात्री। मैत्रेय व्याजजनकादिमहर्षिसङ्घाः। गायन्ति हर्षिभरितास्तव दिव्यकीर्तिम्। श्रीवीरधीर हनुमन्तव सुप्रभातम्। भृङ्गावली च मकरन्दरसं पिबेद्वै। कूजन्त्युतार्धमधुरं चरणायुधाच्च। देवालये गणगभीरसुशङ्खघोषाः। श्रीवीरधीर हनुमन्तव सुप्रभातम्। पम्पा सरोवरसुपुण्यपवित्रतीर्थ। मादाय हेमल। महर्षिसङ्घा तिष्ठन्ति त्वच्चरणपङ्कजसेवनार्थम्। श्रीवीरधीर हनुमन्तव सुप्रभातम्। श्रीसूर्यपुत्रप्रियनाथ मनोज्ञमूर्ते वातात्मजातकपिवीरसुपिङ्गलाक्ष सञ्जीवराय रघुवीरसुभक्तवर्य। श्रीवीरधीर हनुमन्तव सुप्रभातम्।